प्रत्येनोत्तभिता भूमिः सूर्येणोत्तभिता द्यौः ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अधिश्रितः सोमेनादित्या बलिनः सोमेन पृथिवीमहि अथो नक्षत्राणामेषामुपस्थे सोम आहितः सोमम् मन्यते पपिवान्यत्सम् विंशन्त्योषधिम् सोमय्यम् ब्रह्माणो विदुर्नतस्याश्नाति कश्चन आच्छद्विधानैर्गुपितो बार्हतैः सोमरक्षितः ग्रावुणामिच्छृण्वन्तिष्ठसि न ते अश्नाति पार्थिवः यत्त्वा देव प्रपिबन्ति तत आप्यायसे पुनः वायुः सोमस्य रक्षिता समानाम् मास आकृतिः तैभ्या आसेदनुदेयीनाराशंसेन्योचने सूर्याया भद्रविद्वासो गाथयैति परिष्कृतम् चित्तिरा उपबर्हणम् चक्षुरा अभ्यञ्जनम् द्यौर्भूमिः कोश आसीद्यदयात् सूर्यापतिम् स्तोमा आसन् प्रतिधयः कुलीरम् छन्द ओपशः सूर्याया अश्विना वराग्विरा आसीत् पुरोगवः सोमो अवधूजुरभवदश्विना आस्तामुभावरा सूर्याय्यत्पत्येशम् सन्तीम् मनसा सविता ददात् मनो अस्या अन आसीद्यौरा आसीदुदच्छतिः शुक्रावनड्वाः आवास्ताय्यदयात् सूर्यागृहम् सामाभ्यामभीतौ गावौ ते सामनावितः श्रोत्रम् ते चक्रे आस्ताम् दिरिबन्धाश्चराचरः शुचे ते चक्रे यात्याव्यानो अक्ष आहतः अनो मनस्वयम् सूर्यारोहत्प्रयतिपतिम् सूर्याया वहतुः प्रागात्सवितायमवासृजत् अघासु हन्यन्ते गावोऽर्जुन्योः पर्युह्यते यदश्विना पृच्छमानावयातन्द्रिचक्रेण वहतुम् सूर्यायाः विश्वे देवा अनुतद्वा आमजानन् पुत्रः पितरा आववृणीत पूषा यतया आतम् शुभस्पते वरेयम् सूर्यामुप वैकम् चक्रम् वा आमासीत्पदेष्ट्रायतस्थथुः वेदे चक्रे सूर्ये ब्रह्माण ऋतुधा विदुः अथैकम् चक्रम् यद्गुहात तद्धातय इद्विदुः सूर्यायै देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रचेतस इदम् तेभ्यो करन्नमाः पूर्वापरम् च रतो मायजैतौ शिशो क्रीडन्तौ परियातो अध्वरम् विश्वान्यो भुवनाभिचष्टऋतोऽङ्गन्यो विदधज्जायते पुनः नवो नवो भवति जायमानोऽह्ना अङ्केतुर्षसा आमेत्यग्रम् भागम् देवेभ्यो विदधात्यायन् प्रचन्द्रमास्तिरते दीर्घमायोः सुखिम् शुकम् शल्वलिम् विश्वरूपम् हिरण्यवर्णम् सुवृतम् सुचक्रम् आरोह सूर्ये अमृतस्य लोकम् स्योनम् प्रत्येव हतुम् गृणुष्व उदीर्ष्वातः पतिपतीह्येषा विश्वावसुन्नवसा गीर्भिरीळे अन्यामिच्छपि तृषतम् व्यक्ताम् सते भागो जनुषा तस्य विद्धि उदीर्ष्वातो विश्वावसो नमसेणामहे त्वा अन्यामिच्छ प्रफर्व्या अंसञ्जायाम् पत्या आसृज अनृक्षरा ऋजवः सन्तु पन्थायेभिः सखा आयोयन्ति नो वरेयम् समर्यमासम्भगो नो निनीयात् सञ्जास्पत्यम् सुयममस्तु देवाः प्रत्वा मुञ्चामि वरुणस्य पाशाद्येन त्वा बध्नात् सविता सुषेवाः ऋतस्य योनौ सुकृतस्य लोकेरिष्टान् वा सह पत्या दधामि प्रेतो मुञ्चामि नामुतः सुबद्धाममुतस्करम् यथेयमिन्द्रमीड्वः सुपुत्रा सुभगासति पूषात्वेतो न यतो हस्तगृह्याश्विना त्वा प्रवहताम् रथेन गृहाम् गच्छ गृहपत्नी यथासो वशिनी त्वम् विदथमापदासि इह प्रियम् प्रजया ते समृद्ध्यतामस्मिन् गृहे गार्हपत्याय जागृहि येनापत्या तन्वा अंसम् सृजस्वाधानिम् गृहे विदथमावदाथः नीललोहितम् भवति कृत्यासक्तिर्यज्यते एधन्ते अस्याज्ञातयः पतिर्बन्धेषु बध्यते परा आदेहिषा मूल्यम् ब्रह्मभ्यो विभजावसो कृत्यैषा प्रद्वती भूत्या जाया विशते पतिम्
अश्लीलातनोर्भवति विशति पापया आमुया पतिर्यद्बध्वो वाससा स्वमङ्गमभिदित्सते ये बद्धश्चन्द्रम् वहतु यक्ष्मायन्ति जनादनु पुनस्तान्यज्ञया देवानयन्तु यत आगताः मा विदम् परिपन्थिनो य आसीनन्ति दम्पती सुगेभिर्दुर्गमते एतामभद्रान्तरातयः सुमङ्गलेरियम् वधूरिमाम् समेत पश्यत सौभाग्यमस्यै दत्तायाथास्तम् विपरेतन तृष्टमेतत्कटुकमेतदपाष्ठवद्विषमन्नैतदत्तरे सूर्याञ्यो ब्रह्मा विद्यात् स इद्वाधूयमर्हति आशसनम् विशसनमथो अधिविकर्तनम् सूर्यायाः पश्य रूपाणि तानि ब्रह्मा तु शुन्धति गृह्णामि ते सौभगत्वाय हस्तम् मया पत्या आचरश्चर्यसाः भगो अर्यमा सविता पुरन्धिर्मह्यन्ता दुर्गार्हपत्याय देवाः ताम् पोषम् क्षिपतमामेरयस्व यस्याम् बीजम् मनुष्या आपवन्ति यान ऊरू उशती विश्रयाः ते यस्यामुषन्तः प्रहरामशेपम् तुभ्यमग्रे पर्यवहन् सूर्याम् वहतु नासः पुनः पतिभ्यो जायान्दा अग्ने प्रजया सह पुनः पत्नीमग्निरदादायुषा सह वर्चसा दीर्घायुरस्यायः पतिर्जीवातिशरदः शतम् सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये रयिम् च पुत्रांश्चादादग्निर्मह्यमथो इमाम् इहैव स्तम् मावियोष्टम् विश्वमायुर्व्यश्नुतम् क्रीडन्तौ पुत्रैर्नतृभिर्मोदमानौ स्वे गृहे आनः प्रजाञ्जनयतु प्रजापतिराजरसाय समनक्त्वर्यमा अदुर्मङ्गलीः पतिलोकमाविशसन्नो भवद्विपदेशम् चतुष्पदे अघोरचक्षुरपतिघ्नेति शिवा पशुभ्यः सुमनाः सुवर्चाः वीरसूर्देवकामास्यो नाशन्नो भवद्विपदेशम् चतुष्पदे इमाम् त्वमिन्द्रमेभ्यः सुपुत्राम् सुभगाम् कृणु दशास्याम् पुत्रानाथे एहि पतिमेकादशम् कृधि सम्राज्ञीष्पशुरे भव सम्राज्ञीष्पश्रुवाम् भव दनान्दरि सम्राज्ञी भव सम्राज्ञी अधिते वृषो समञ्जन्तु विश्वे देवाः समापो हृदयानिनौ सम्मातरिश्वासन्धाता समुदेष्ट्री एतधातुनौ अविधवा भववर्षाणि शतम् सा आग्रन्तु सुव्रता तेजस्वी च यशस्वी च धर्मपत्नी पतिव्रता जनयद्बहुपुत्राणि मा च दुःखम् लभेत्वजित् भर्ता ते सोमपा नित्यम् भवेद्धर्मपरायणः अष्टपुत्रा भवत्वम् च सुभगा च पतिव्रता भर्तुश्चैव पितुर्भ्रातुर्हृदया आनन्दिनी सदा इन्द्रस्य तु यथेन्द्राणी श्रीधरस्य यथा श्रिया शङ्करस्य यथा गौरी तद्भर्तुरपि भर्तरि अत्रेर्यथानुसूया स्याद्वसिष्ठस्याप्यरुन्धति कौशिकस्य यथा सती तथा त्वमपि भर्तरि ध्रुवैति पोष्यामयि मह्यन्तादाद्बृहस्पतिः मया पत्याः प्रजावती सन्ध्येव शरदः शतम्।